सर्वेभ्यः सुप्रभातम्। तर्कभाषा कक्षां प्रति सर्वेषां हार्दं स्वागतम्। मङ्गलश्लोकं वदामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्वित तर्कभाषा प्रकाश्यते तस्य कृते मयेष। पूर्वतनकक्षासु वयं प्रमाणप्रमेय इति निरूपण द्वारा विषयं अवगतवन्तः। अधुना वयं प्रामाण्यवादः इति विषयपर्यन्तम् आगताः स्मः। इदमिदानीं निरूप्यते इति अत्र अस्ति प्रामाण्यवादः अयम्। चत्वारि प्रमाणानि निरूपितानि, प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः इति। तेषां निरूपणानन्तरम् अर्थापत्तिः किमर्थं पृथक् प्रमाणं न, अभावः किमर्थं पृथक् प्रमाणं न इत्यपि निरूपितम्। इदानीं प्रामाण्यवादं निरूपयितुम् उद्युक्तः अस्ति। एतस्य वादस्य नाम एव प्रामाण्यवादः इति। आदौ पङ्क्तिं पठामि। इदमिदानीं निरूप्यते। जलादिज्ञाने जाते तस्य प्रामाण्यम् अवधार्य कश्चित् जलादौ प्रवर्तते। कश्चित्तु सन्देहादेव प्रवृत्तः प्रवृत्त्युत्तरकाले जलादिप्रतिलम्भे जाते प्रामाण्यम् अवधारयति इति वस्तुगतिः। अत्र कश्चिदाह प्रागेव प्रवृत्तेः प्रामाण्यम् अवधार्य पुरुषः प्रवर्तते स्वत एव प्रामाण्य अवधारणात्। अस्य अर्थः येनैव यज्ञानं गृह्यते तेनैव तद्गतं प्रामाण्यमपि, न तु ज्ञानग्राहकादन्यत् ज्ञानधर्मस्य प्रामाण्यस्य ग्राहकम्। तेन ज्ञानग्राहक अतिरिक्त अनपेक्षत्वमेव स्वतस्त्वं प्रामाण्यस्य। ज्ञानं च प्रवृत्तेः पूर्वमेव गृहीतम्। कथमन्यथा प्रामाण्य अप्रामाण्य सन्देहोऽपि स्यात्। अनधिगते धर्मिणि सन्देह अनुदयात्। तस्मात् प्रवृत्तेः पूर्वमेव ज्ञातता अन्यथा अनुपपत्तिप्रसूतया अर्थापत्त्या ज्ञाने गृहीते ज्ञानगतं प्रामाण्यमपि अर्थापत्त्या एव गृह्यते, ततः पुरुषः प्रवर्तते। न तु प्रथमं ज्ञानमात्रं गृह्यते, ततः प्रवृत्त्युत्तरकाले फलदर्शनेन ज्ञानस्य प्रामाण्यम् अवधार्यते इति। अत्र अस्माभिः विषयः किञ्चित् स्पष्टं ज्ञातव्यः। अत्र यदि पङ्क्तीन् वयं पश्यामः, विषयः किञ्चित् क्लिष्ट इव अस्माकं प्रतिभाति, किन्तु तथा किमपि नास्ति। विषयः अत्यन्तं सरल एव। नैयायिकानाम् एतद् वैशिष्ट्यमस्ति, बहु अत्यन्तं सरलमपि विषयं, किञ्चित् पदानि, वैशिष्ट्यपूर्णानि पदानि योजयित्वा विषयं सम्यक् निर्दुष्टं प्रतिपादयन्ति। सा एव नैयायिकानां शैली। अत्रापि तथैव विषयः अत्यन्तं सरल एव अस्ति, प्रतिपादनप्रकारः किञ्चित् विशिष्टः अस्ति। अस्माभिः पङ्क्तिपठनात् पूर्वं विषयः किञ्चित् सामान्यतः ज्ञातव्यः। अत्र अयं वादः प्रामाण्यवादः इति भवद्भिः ज्ञातमेव। अत्र शिरोनाम एव अस्ति प्रामाण्यवादः इति। अयं प्रामाण्यवादः इति कस्य प्रामाण्यमुच्यते इति प्रश्नः। तत्र अस्माभिः एतद् ज्ञातव्यं, ज्ञानस्य प्रामाण्यमुच्यते। किमपि ज्ञानम् अस्माकं यदा उत्पद्यते तदा तत्र चिन्त्यते तैः तद् ज्ञानं प्रमाणं न वा इति। अयमेव प्रामाण्यवादः। एतद् यद् ज्ञानस्य प्रामाण्यम् इति अस्ति, तद् ज्ञानस्य प्रामाण्यं द्विविधं स्वीक्रियते एतेषु शास्त्रेषु। अत्र पूर्वपक्षः तु मीमांसकानामेव। अत्र मीमांसकानां नैयायिकानां च परस्परं वादः प्रवर्तमानः अस्ति। अत्र मीमांसकानां मतमस्ति स्वतः प्रमाणम् इति। नैयायिकानां मतमस्ति परतः प्रमाणम् इति।
एतद् विषयद्वयम् अस्माभिः आदौ एव स्पष्टम् अवगन्तव्यम्, अनन्तरं पङ्क्तिः सरला अवगम्यते। मीमांसकानां मते स्वतः प्रामाण्यं भवति, नैयायिकानां मते परतः प्रामाण्यं भवति। किम् इत्यस्य तात्पर्यं स्वतः प्रामाण्यं परतः प्रामाण्यम् इत्यस्य? मीमांसकाः एवं वदन्ति, स्वतः प्रमाणम् इति नाम ज्ञानं तु स्वयं जायते अस्माकम्, किमपि वस्तु पश्यामः ज्ञानं जायते। तद्गतं प्रामाण्यमपि नाम ज्ञाने विद्यमानं यत् प्रामाण्यं तदपि स्वयमेव गृह्यते इति मीमांसकाः वदन्ति, तदेव स्वतः प्रमाणम् इति। नैयायिकाः वदन्ति ज्ञाने विद्यमानं यत् प्रामाण्यमस्ति तत् स्वयं न गृह्यते, तत् परतः प्रमाणम्, अन्यत् किमपि तत्र प्रमाणम् आवश्यकं, तत् परतः गृह्यते इति मीमांसकानां नैयायिकानां च परस्परं मतभेदः। तत् कथमित्येव अत्र प्रामाण्यवादे निरूप्यते, अत्र निरूपणं किञ्चित् दीर्घमस्ति, तत् कथमिति स्पष्टमेव भविष्यति अग्रे। किन्तु सामान्यतः अस्माभिः ज्ञातव्यं मीमांसकानां मतं स्वतः प्रमाणम् इति मतं, नैयायिकानां मतं परतः प्रमाणम् इति मतं, तत् कथमिति स्वयमेव निरूपयिष्यति अग्रे, अत्र पङ्क्तिषु निरूप्यते, इदमिदानीं निरूप्यते इत्यनेन। कश्चन प्रसिद्धः श्लोकः अपि अस्ति प्राचीनः, शङ्कराचार्याणां काले प्रायः एवमासीत् इति प्रथा श्रूयते। स्वतः प्रमाणं परतः प्रमाणं कीराङ्गना यत्र गिरं गिरन्ति द्वारस्थ नीडान्तरसन्निरुद्धाः जानीहि तत् मण्डनपण्डितौघः इति श्लोकः अस्ति। कश्चित् जिज्ञासुः तस्मिन् काले मण्डनमिश्राणां गृहं कुत्र इति अन्विषन् आसीत्। मार्गे कञ्चन पृष्टवान् सः, मण्डनमिश्रवर्याणां गृहं कुत्र भवति, अहं न जानामि, भवन्तः दर्शयन्तु इति। तदा कश्चित् पथिकः एवम् उक्तवान्, यदि भवान् तत्र मार्गे गच्छन् भवति, यदा तत्र गमनकाले तत्र पञ्जरे बद्धाः शुकाः अपि स्वतः प्रमाणं परतः प्रमाणं स्वतः प्रमाणं परतः प्रमाणम् इति यदि शुकाः अपि पूजन्तः दृश्यन्ते, तद् गृहमेव मण्डनमिश्रवर्यस्य गृहम् इति जानातु इति पथिकः कश्चन वदति। नाम एतत् मीमांसकानाम् अन्येषां नैयायिकानाम् अथवा वेदान्तिनां च एवमेव मुख्यः वादविषयः, स्वतः प्रमाणं वा परतः प्रमाणं वा इति। श्लोकः एव तादृशः अस्माभिः प्राप्यते, नाम तस्मिन् काले तथा प्रसिद्धा एषा वादसरणिः प्रसिद्धा एव आसीत् इति। स्वतः प्रमाणं परतः प्रमाणं कीराङ्गना यत्र गिरं गिरन्ति, शुकाः यत्र गिरं गिरन्ति वदन्ति, कीदृशाः शुकाः? द्वारस्थ नीडान्तर सन्निरुद्धाः, द्वारे विद्यमाने नीडे बद्धाः शुकाः। जानीहि तद् मण्डन पण्डितौघः, तदेव मण्डनमिश्रवर्यस्य गृहम् इति जानातु इति श्लोकस्य तात्पर्यम्। नाम स्वतः प्रमाणं परतः प्रमाणमिति शास्त्रेषु तावान् मुख्यः विषयः भवति। अत्र तर्कभाषाग्रन्थेऽपि प्रामाण्यवादः इति मुख्यः विषयः स्वीकृतः, न्यायग्रन्थेषु अपि प्रामाण्यवादः अत्यन्तं प्रमुखः एव। तत् कथमिति वयम् एकैकशः विषयं पश्यामः। इदमिदानीं निरूप्यते, जलादिज्ञाने जाते तस्य प्रामाण्यम् अवधार्य कश्चित् जलादौ प्रवर्तते। अत्र उदाहरणं ते तत् स्वीकुर्वन्ति तर्कभाषायां। जलादिज्ञाने जाते, जलं कश्चित् दृष्टवान् सरोवरे अथवा कूपे जलमस्ति। जलादिज्ञाने जाते, एतत् जलम् इति यदा सः अवगच्छति, जलादिज्ञाने जाते तस्य प्रामाण्यम् अवधार्य, तस्य प्रामाण्यं निश्चित्य, इदं यत् पुरतः दृश्यमानं जलं तत् प्रमारूपं नाम यथार्थम् इति प्रामाण्यम् अवधार्य कश्चित् जलादौ प्रवर्तते।
कश्चित् जलं स्वीकर्तुं प्रवर्तते अथवा तत्र पुरतः यदि कूपः अस्ति जलम् इति प्रामाण्यं प्राप्य तत्र गत्वा स्नानार्थं वा अथवा जलं पूजार्थं जलम् आनेतुं वा जलादौ प्रवर्तते कश्चित्तु सन्देहादेव प्रवृत्तः अन्यः कश्चन सन्देहादेव प्रवृत्तः इदं जलं स्यात् वा इति सन्देहादेव प्रवृत्तः प्रवृत्तिः प्रवृत्तिं दर्शयति प्रवृत्त्युत्तरकाले प्रवृत्तेरनन्तरं जलादि प्रतिलम्भे सति जलं यदा प्राप्नोति प्रतिलम्भे सति प्रामाण्यम् अवधारयति इति वस्तुगतिः प्रामाण्यं जानाति इति वस्तुस्थितिः अत्र कश्चिदाः नाम मीमांसकानां मतम् इदानीम् उपस्थापयति प्रवृत्तेः प्रागेव प्रामाण्यम् अवधार्य पुरुषः प्रवर्तते स्वत एव प्रामाण्ये अवधारणात् प्रागेव प्रवृत्तेः प्रामाण्यम् अवधार्य पुरुषः प्रवर्तते स्वत एव प्रामाण्ये अवधारणात् मीमांसकानां मतमत्र पूर्वपक्षरूपेण निरूप्यते प्रागेव प्रवृत्तेः पूर्वमेव प्रामाण्यम् अवधार्य प्रामाण्यं निश्चित्य पुरुषः प्रवर्तते पुरुषः प्रवृत्तिं करोति स्वत एव प्रामाण्यवधारणः स्वयमेव प्रामाण्यमस्ति इति अस्माकं मतं नाम मीमांसकानां मतं प्रामाण्य अवधारणात् निश्चयात् अवधारणम् इत्यस्य निश्चयः इत्यर्थः प्रवृत्तेः पूर्वमेव प्रामाण्यम् अवधार्य ज्ञात्वा पुरुषः प्रवर्तते कथं स्वत एव प्रामाण्यवधारणः स्वतप्रमाणम् इति अस्माकं मतमस्ति अतः प्रवृत्तेः पूर्वमेव प्रामाण्यम् अस्माभिः निश्चितमस्ति अतः पुरुषः प्रवर्तते इति अत्र अन्यः अपि विषयः अस्माभिः ज्ञातव्यः मीमांसकानां मते किमपि ज्ञानं भ्रमः इति नास्त्येव तेषां मते सर्वं ज्ञानमपि प्रमात्मकमेव अतः तेषां मते एतत् वैशिष्ट्यं यत्किमपि ज्ञानं ते प्राप्नुवन्ति तत्सर्वमपि तेषां मते प्रमा इत्येव ते स्वीकुर्वन्ति भ्रमः इति अथवा संशयः इति तादृशं ज्ञानमेव तेषां मते नास्ति तत्र मीमांसकानां मतं निरूप्यते येनैव यज्ञानं गृह्यते तेनैव तद्गतं प्रामाण्यमपि ततः प्रमाणम् इति मतं निरूपयन्ति येनैव येन पुरुषेण यज्ञानं गृह्यते यादृशं किमपि ज्ञानम् इति गृहीतम् अत्र उदाहरणं जलज्ञानम् इति ज्ञानं गृह्यते तेनैव तेन पुरुषेणैव तद्गतं प्रामाण्यमपि तत्र विद्यमानं प्रामाण्यमपि नाम इदं जलं प्रमा इत्याकारकं ज्ञानमपि प्रामाण्यमपि गृह्यते तेनैव गृह्यते न तु ज्ञानग्राहकादन्यत् ज्ञानधर्मस्य प्रामाण्यस्य ग्राहकम् अन्यत् किमपि प्रमाणम् इति नास्ति ज्ञानग्राहकं किमपि अन्यदस्ति ज्ञानधर्मः यः प्रामाण्यम् इति ज्ञानस्य यः धर्मः अस्ति तद् ग्राहकम् इति नास्ति नाम अत्र अस्माभिः इतोपि स्पष्टं ज्ञातव्यं ज्ञानं यत् अस्माभिः प्राप्यते अथवा ज्ञानम् इति यदस्ति इदं जलज्ञानम् अत्र जलमस्ति इति ज्ञानम् इतोपि एकं सोपानमस्ति प्रामाण्यम् इति इदं ज्ञानं प्रमा इति अग्रिमं सोपानम् आदौ अत्र जलमस्ति इति ज्ञानं तदनन्तरम् एतत् जलं प्रमा इति ज्ञानम् अथवा तत्र एतत् जलज्ञानं यदस्ति इदं ज्ञानं प्रमा इति अग्रिमं सोपानम् प्रथमं यत् ज्ञानं जातमस्माकम् इदं जलम् इत्याकारकं तत् तत्र यत् ज्ञानं जातं तत्र प्रामाण्यमपि अस्माकम् अस्ति तत् प्रामाण्यं ज्ञानस्य धर्मः एते मीमांसकाः वदन्ति ज्ञानग्राहकात् अन्यत् ज्ञानधर्मस्य ग्राहकमिति नास्ति अतः तेन ज्ञानग्राहक अतिरिक्त अनपेक्षत्वमेव स्वतस्त्वं प्रामाण्यस्य
तर्हि अस्माकं मते स्वतः प्रमाणम् इत्यस्य किं तात्पर्यम् इत्युक्ते ज्ञानग्राहक अतिरिक्त अनपेक्षत्वमेव स्वतस्त्वं प्रामाण्यस्य। ज्ञानग्राहकात् अन्यत् अतिरिक्तं प्रमाणं नापेक्षते, एतदेव प्रामाण्यस्य स्वतस्त्वं। स्वतः प्रमाणम् अथवा प्रामाण्यस्य स्वतस्त्वम् इत्यस्य कः अर्थः? ज्ञानग्राहक अतिरिक्त अनपेक्षत्वम्। भवतां यत्र ज्ञानं जातं, ज्ञानग्राहकं यदासीत्, तस्मात् ज्ञानग्राहकात् अतिरिक्तप्रमाणम् यदि नापेक्षते, अतिरिक्त अनपेक्षत्वमेव प्रामाण्यस्य स्वतस्त्वम्। नाम प्रामाण्यम् अवगन्तुं ज्ञानग्राहकात् अन्यत् प्रमाणं न अपेक्षते इति स्वतः प्रमाणम् इत्यस्य अथवा प्रामाण्यस्य स्वतस्त्वम् इत्यस्य अर्थः। ज्ञानं तर्हि किम्? ज्ञानञ्च प्रवृत्तेः पूर्वमेव गृहीतम्। ज्ञानं प्रवृत्तेः पूर्वमेव ज्ञातमस्ति। इदं जलम् इति प्रवृत्तेः पूर्वमेव, जल आहरणात् पूर्वमेव ज्ञानं जातमस्ति। कथमन्यथा, मीमांसकः वदति अत्र, कथमन्यथा प्रामाण्य अप्रामाण्य सन्देहोऽपि स्यात्? यदि भवन्तः जलमित्येव न जानन्ति तर्हि सन्देहः एव अग्रे न भवति खलु, प्रामाण्य इदं प्रमाणं वा अप्रमाणं वा इति सन्देहोऽपि स्यात्। अनधिगते धर्मेणि सन्देह अनुदयात्, अनधिगते धर्मेणि, धर्मी एव न ज्ञातः चेत्, न अधिगतश्चेत् सन्देहः एव न भवति। अतः धर्मी अधिगतः भवत्येव, तद्गतं प्रामाण्यमपि पूर्वमेव ज्ञातमस्ति। तस्मात् प्रवृत्तेः पूर्वमेव ज्ञातता अन्यथा अनुपपत्तिप्रसूतया अर्थापत्या ज्ञाने गृहीते ज्ञानगतं प्रामाण्यमपि अर्थापत्या एव गृह्यते, ततः पुरुषः प्रवर्तते। न तु प्रथमं ज्ञानमात्रं गृह्यते, ततः प्रवृत्त्युत्तरकाले फलदर्शनेन ज्ञानस्य प्रामाण्यम् अवधार्यते इति। प्रथमं ज्ञानमात्रं गृह्यते, तदनन्तरं प्रवृत्त्युत्तरकाले फलदर्शनेन, फलं दृष्ट्वा ज्ञानस्य प्रामाण्यम् अवधारयेति इति न तु इति अत्र उक्तम् आरम्भे। न तु प्रथमं ज्ञानमात्रं गृह्यते, ततः प्रवृत्त्युत्तरकाले फलदर्शनेन ज्ञानस्य प्रामाण्यम् अवधारयते इति न इत्यत्र अन्वयः। अतः तेषां मते किमस्ति? स्वतः प्रमाणम् इति अस्ति, अथवा प्रामाण्यस्य स्वतस्त्वम् इति, प्रामाण्यमपि स्वयमेव गृह्यते इति। नैयायिकानां मतं किमस्ति? प्रथमं ज्ञानमात्रं भवति, तदनन्तरं ज्ञानस्य प्रामाण्यम् इति नैयायिकानां मतम्। परतः प्रमाणम् इति नैयायिकाः, तत् कथमिति अग्रे निरूप्यते सिद्धान्ते। अयं पूर्वपक्षः। तस्मात् प्रवृत्तेः पूर्वमेव ज्ञातता अन्यथा अनुपपत्तिप्रसूतया अर्थापत्या ज्ञाने गृहीते ज्ञानगतं प्रामाण्यमपि अर्थापत्या एव गृह्यते, ततः पुरुषः प्रवर्तते इति ते वदन्ति मीमांसकाः। अर्थापत्तिः अपि अत्र तैः स्वीक्रियते, मीमांसकानां प्रसिद्धं प्रमाणम् अर्थापत्तिः। वयं पूर्वतनकक्षायाम् अर्थापत्तिविषये ज्ञातवन्तः। पीनो देवदत्तः दिवानभुङ्क्ते इति अर्थापत्तिवाक्यम्। तस्य तात्पर्यं किम्? रात्रौ भुङ्क्ते इति। पीनो देवदत्तः, देवदत्तः स्थूलः अस्ति, दिवानभुङ्क्ते, दिवा भोजनं न करोति। तात्पर्यं किं सिद्ध्यति? अतः रात्रौ भुङ्क्ते इति, एषा एव अर्थापत्तिः। दिवा अभुञ्जानत्वे सति पीनत्वात्, देवदत्तः दिने भोजनं न करोति किन्तु स्थूलः अस्ति, तेन अर्थापत्या, अर्थापत्तिप्रमाणेन अर्थम् आपद्यते, तत्र अर्थस्य आपादनं क्रियते। कीदृशस्य अर्थस्य? दिवा अभुञ्जानत्वे सति पीनत्वात्, दिने भोजनं न करोति चेदपि पीनः अस्ति, स्थूलः अस्ति इत्यतः रात्रौ भुङ्क्ते इति अर्थः अस्माभिः तत्र आपाद्यते। एषा एव अर्थापत्तिः। अत्रापि
ज्ञातता अन्यथा अनुपपत्ति प्रसूतया अर्थापत्या इति सह कथयति। तेषां मते अन्यदेकं अधिकं ते स्वीकुर्वन्ति। ज्ञातता इति कश्चन पदार्थः तैः स्वीक्रियते। ज्ञानमस्ति तस्मिन् तस्य अग्रिमे सोपाने ज्ञातता इत्यपि किञ्चन तैः स्वीक्रियते। तत् कथमिति ते एव अग्रे निरूपयन्ति। अग्रिमपङ्क्तिषु तदस्ति, तद्विषये अस्ति। ते एवं वदन्ति, तस्मात् प्रवृत्तेः पूर्वमेव ज्ञातता अन्यथा अनुपपत्ति प्रसूतया अर्थापत्या ज्ञाने गृहीते ज्ञानगतं प्रामाण्यमपि अर्थापत्या एव गृह्यते। प्रवृत्तेः पूर्वमेव ज्ञातता अन्यथा अनुपपत्ति प्रसूतया अर्थापत्या, ज्ञाततां विना एतत् ज्ञानं गृहीतुं न शक्यते इति ते अर्थापत्तिं कथयन्ति। सा च अर्थापत्तिः प्रवृत्तेः पूर्वमेव भवति, नाम प्रवृत्तेः पूर्वकाले एव ज्ञानगतं प्रामाण्यमपि गृह्यते। ज्ञाने गृहीते ज्ञानगतं प्रामाण्यमपि अर्थापत्या एव गृह्यते। एतद्विना तद् न सम्भवति, नाम ज्ञानगतं प्रामाण्यमिति नाङ्गीकुर्मः तर्हि ज्ञानमपि नोत्पद्यते। तेषां मते किमस्ति, ज्ञानं गृह्यते तद्गतं प्रामाण्यमपि तत्समकाले एव गृह्यते। अतः पुरुषः प्रवर्तते। अतः ज्ञानं स्वतः प्रमाणम् इति मीमांसकानां मतम्। तदनन्तरं नैयायिकाः अत्र सिद्धान्तं वदन्ति। एतत् नैयायिकानां मतमस्ति। तदनन्तरं पुनः मीमांसकानाम् आक्षेपः, पुनः नैयायिकानां समाधानम् इति एतत् किञ्चित् दीर्घमेव अस्ति, क्रमशः अस्माभिः अवगन्तव्यम्। कुत्रचित् यदि सम्यक् नावगम्यते इति अस्ति, अहं दृष्ट्वा पुनरपि वदिष्यामि। अत्र उच्यते, ज्ञातता अन्यथा अनुपपत्तिप्रसूतया अर्थापत्या ज्ञानं गृह्यते इति यदुक्तं तदेव वयं न मृष्यामहे। नैयायिकः अत्र कथयति, ज्ञातता भवद्भिः किमुक्तं, ज्ञातता अन्यथा अनुपपत्तिप्रसूतया अर्थापत्या ज्ञानं गृह्यते इति उक्तं भवद्भिः इति यदुक्तं तदेव वयं न मृष्यामहे। तदेव अस्माभिः अङ्गीकर्तुं न शक्यते। पङ्क्तिं पठामि, तया प्रामाण्यग्रहस्तु दूरत एव। तथा हि इदं किल परस्य अभिमतं, घटादिविषये ज्ञाने जाते मया ज्ञातोऽयं घटः इति घटस्य ज्ञातता प्रतिसन्धीयते। तेन ज्ञाने जाते सति ज्ञातता नाम कश्चित् धर्मः जातः इत्यनुमीयते। स च ज्ञानात् पूर्वम् अजातत्वात् ज्ञाने जाते च जातत्वात् अन्वयव्यतिरेकाभ्यां ज्ञानेन जन्यते इति अवधार्यते। एवञ्च ज्ञानजन्यः असौ ज्ञातता नाम धर्मः ज्ञानमन्तरेण नोपपद्यते कारणाभावे कार्य अनुदयात्। तेन अर्थापत्या स्वकारणं ज्ञानं ज्ञाततया आक्षिप्यते इति। न च एतद्युक्तं ज्ञानविषयता अतिरिक्तायाः ज्ञाततायाः अभावात् इति नैयायिकाः तत्र सिद्धान्तं प्रतिपादयन्ति। अत्रोच्यते, नैयायिकाः एवं सिद्धान्तं वदन्ति, भवद्भिः यदुक्तं ज्ञातता अन्यथा अनुपपत्तिप्रसूतया अर्थापत्या ज्ञानं गृह्यते इति तदेव वयं न मृष्यामहे, तदेव वयं नाङ्गीकुर्मः। किमर्थं नाङ्गीकुर्मः? तस्य प्रामाण्यं तु दूरत एव, तस्य प्रामाण्यं स्वयं गृह्यते इति वयं नाङ्गीकुर्मः। तस्य प्रामाण्यग्रहस्तु, तस्य प्रामाण्यज्ञानं तु दूरतः एव भवति। तथा हि इदं किल परस्य अभिमतम्, एतदेव खलु भवताम् अभिमतं, परस्य अभिमतं।
कीदृशमस्ति भवतां मतं, मीमांसकानां भवतां मतं कीदृशमस्ति? घटादि विषये ज्ञाने जाते मया ज्ञातोऽयं घटः इति घटस्य ज्ञातता प्रतिसन्धीयते। तेन ज्ञाने जाते सति ज्ञातता नाम कश्चित् धर्मः जातः इत्यनुमीयते। स च ज्ञानात् पूर्वम् अजातत्वात् ज्ञाने जाते च जातत्वात् अन्वयव्यतिरेकाभ्यां ज्ञानेन जन्यते इति अवधार्यते। तत्र ते एवं कथयन्ति, भवतां मतं किमस्ति? इदं किल परस्य अभिमतं। तत्र स्वरे एव ते अस्वारस्यं द्योतयन्ति, भवतां मतम् एतदेव खलु, सम्यक् नास्ति इत्यर्थः। तत्र इदं किल परस्य अभिमतम्, एतदेव खलु भवताम् अभिप्रायः, परस्य नाम पूर्वपक्षिणः इत्यर्थः। कथमस्ति भवतां मतं? घटादिविषये ज्ञाने जाते मया ज्ञातोऽयं घटः इति घटस्य ज्ञातता प्रतिसन्धीयते। भवतां घटविषयकं ज्ञानं जातम्, अयं घटः इत्याकारकं ज्ञानं भवताम् उत्पन्नम्। तदनन्तरं मया ज्ञातोऽयं घटः इति अन्यत् ज्ञानम् उत्पन्नम्। अत्र ज्ञानद्वयमस्ति, अत्र स्पष्टम् अस्माभिः ज्ञातव्यम्। आदौ अयं घटः इत्याकारकं ज्ञानम्, तदनन्तरं मया ज्ञातोऽयं घटः इति ज्ञानम्, एतदपि अन्यज्ञानम्। तेन ज्ञानेन ज्ञातता इति काचिदस्ति इति मीमांसकाः वदन्ति। मया ज्ञातोऽयं घटः इति घटस्य ज्ञातता प्रतिसन्धीयते। कः अर्थः तस्य? तेन ज्ञाने जाते सति ज्ञातता नाम कश्चित् धर्मः जातः इत्यनुमीयते। ज्ञानं जातं, तदनन्तरं ज्ञातता इति कश्चित् धर्मः जातः इति, उत्पन्नः इति अनुमीयते। स च धर्मः, ज्ञातता इति यः धर्मः, ज्ञानात् पूर्वम् अजातत्वात्। स च धर्मः ज्ञानात् पूर्वं नासीत्। मया ज्ञातोऽयं घटः इति तस्मात् पूर्वं, ज्ञानात् पूर्वं सा ज्ञातता नासीत्। ज्ञाने जाते च जातत्वात्, ज्ञानं यदा उत्पन्नं तदनन्तरम् एषा ज्ञातता उत्पन्ना। अतः अन्वयव्यतिरेकाभ्यां ज्ञानेन जन्यते इति अवधार्यते। ज्ञाने सति ज्ञातता, ज्ञानाभावे ज्ञातता अभावः इति अन्वयव्यतिरेकाभ्यां ज्ञानेन जन्यते इति अवधार्यते। ज्ञानेन जायते इति अवधार्यते, निश्चीयते। एवञ्च ज्ञानजन्यः असौ ज्ञातता नाम धर्मः। अतः ज्ञानजन्यः असौ धर्मः, कः धर्मः? ज्ञातता नाम धर्मः। ज्ञानमन्तरेण नोपपद्यते, ज्ञानं विना ज्ञातता नास्ति, तत्तु अत्यन्तं सहजमेव। कारणाभावे कार्यानुदय, कारणमेव नास्ति चेत् कार्यमपि नोत्पद्यते। तेन अर्थापत्या स्वकारणं ज्ञानं ज्ञाततया आक्षिप्यते इति एतावत्पर्यन्तं मीमांसकानां मतं नैयायिकैः अनूदितम्। तेन अर्थापत्या स्वकारणं ज्ञानं ज्ञाततया आक्षिप्यते इति, अतः ज्ञानं कारणं ज्ञातता कार्यं। तत्र अर्थापत्तिद्वारा ज्ञानं ज्ञाततां प्रति कारणमपि आक्षिप्यते, तेन स्वीक्रियते। न च एतद्युक्तम्, अत्र नैयायिकाः वदन्ति, न च एतद्युक्तम्, एतद् भवतां यत् मतमस्ति स्वतः प्रमाणम् इति मतं, न च एतद्युक्तम्, एतत् समीचीनं नास्ति। किमर्थं समीचीनं नास्ति? ज्ञानविषय अतिरिक्तायाः ज्ञाततायाः अभावात्। ज्ञानविषयः इति वयमपि स्वीकुर्मः, ज्ञानविषयः ज्ञानम् इति भवति। इदानीम् अयं घटः इत्याकारकं ज्ञानमस्ति, तस्मिन् घटे ज्ञानं, तस्मिन् ज्ञाने घटः अपि विषयः अस्ति, तत् वयमपि स्वीकुर्मः। किन्तु तदतिरिक्तं ज्ञातता इति भवतां यत् मतमस्ति तस्य अभावः,
ज्ञान विषय अतिरिक्तायाः ज्ञाततायाः अभावात् एतद् अंगीकर्तुं ज्ञातता इति अधिकं अंगीकर्तुं न शक्यते तद् अतिरिक्तं नास्ति इति नैयायिकाः वदन्ति। तदनन्तरं पुनरपि मीमांसकः आक्षेपम् अनुवर्तयति। मीमांसकः पुनः वदति ननु ज्ञानजनित ज्ञातता आधारत्वमेव हि घटादेः ज्ञानविषयत्वं तथा हि। मीमांसकः इदानीं वदति भवद्भिः उच्यते खलु ज्ञातता इति अन्यद् नास्ति ज्ञानविषयत्वमिति, तत् तथा नास्ति, भवताम् अभिप्रायः समीचीनः नास्ति, वयं पुनः सम्यक् वदामः इति मीमांसकाः वदन्ति। ननु ज्ञानजनित ज्ञातता आधारत्वमेव हि घटादेः ज्ञानविषयत्वम्। वयं वदामः अत्र ज्ञानविषयत्वमिति यदस्ति तदेव वयं सम्यक् वदामः, ज्ञातता इति यदस्ति तत् सम्यक् प्रतिपादयामः। ज्ञानजनित ज्ञातता आधारत्वमेव घटादेः ज्ञानविषयत्वम्। अत्र ज्ञातता इति नूतनम् इति किमपि नास्ति अधिकमिति, ज्ञानविषयत्वमस्ति खलु घटादेः, तदेव वयं ज्ञातता इति वदामः इति ते वदन्ति। ज्ञानजनित ज्ञातता आधारत्वमेव घटादेः ज्ञानविषयत्वम्। तथैव नैयायिकानाम् उपरि ते आक्षेपमपि कुर्वन्ति, कीदृशं घटादेः ज्ञानविषयत्वं ते वदन्ति। ज्ञानजनित ज्ञातता आधारत्वं यद् भवद्भिः स्वीक्रियते ज्ञानविषयत्वम् इति, ज्ञानविषयत्वं भवद्भिरपि स्वीक्रियते, अस्माभिरपि स्वीक्रियते, किन्तु वयम् इतोपि स्पष्टं वदामः ज्ञानजनित ज्ञातता आधारत्वं। ज्ञानेन यज्जातं ज्ञातता इति, तस्य आधारः यः अस्ति सः एव ज्ञानविषयः घटादेः इति वदामः। कथं तद् तथा हि न तावत् तादात्म्येन विषयत। भवतां मते किमस्ति, तादात्म्येन स्वीकुर्वन्ति भवन्तः, तद् नैयायिकाः अग्रे प्रतिपादयन्ति तादात्म्यं कीदृशम् इति। विषयविषयिणोः घटतज्ञानयोः तादात्म्य अनभ्युपगमात्। विषयविषयिणोः अत्र ज्ञानं विषयी, घटः विषयः, अत्र घटज्ञानं यज्जायते घटज्ञाने घटः विषयः, विषयीकः ज्ञानम्, तयोः तादात्म्यं न सम्भवति इति मीमांसकः आक्षिपति। भवतां नैयायिकानां मते किमस्ति, तादात्म्यं स्वीक्रियते तत्र, किन्तु वस्तुतः चिन्त्यमाने तादात्म्यं न सम्भवति खलु इति मीमांसकः तान् आक्षिपति। विषयविषयिणोः घटतज्ञानयोः तादात्म्य अनभ्युपगमात्, तयोः तादात्म्यम् अङ्गीकर्तुं न शक्यते। यदि तादात्म्यमिति अङ्गीक्रियेत तदुत्पत्त्या तु विषयत्वे इन्द्रियादेरपि विषयत्वापत्तिः इति। भवन्तः तादात्म्यमिति स्वीकुर्वन्ति, इन्द्रियं खलु ज्ञानस्य कारणम्, इन्द्रियादेरपि विषयत्वापत्तिः, इन्द्रियमपि विषयः इति स्वीकरणीयं स्यात् भवतां मते। अतः विषयविषयिणोः घटतज्ञानयोः तादात्म्यम् अङ्गीकर्तुं न शक्यते। इन्द्रियादेरपि तस्य ज्ञानस्य उत्पत्तिः, इन्द्रियादेव खलु ज्ञानम् उत्पद्यते, अतः घटः अन्यः ज्ञानमन्यत इति तयोः तादात्म्यं स्वीकर्तुं न शक्यते, तौ भिन्नमेव पदार्थौ इति मीमांसकः वदति। इतोपि सः अनुमानं करोति, अर्थापत्तिं करोति, अनुमानं न अत्र अर्थापत्तिं करोति मीमांसकः। ज्ञानेन घटे किञ्चित् जनितम्, येन घट एव तस्य ज्ञानस्य विषयः नान्यः इति तेषाम् अर्थापत्तिः इत्येवं अर्थापत्या ज्ञातता सिद्ध्यति इति ते वदन्ति। तेन इदम् अनुमीयते, अस्माभिः एवम् अनुमानं क्रियते, नाम अर्थापत्तिः क्रियते, ज्ञानेन ज्ञानद्वारा घटे किञ्चित् जनितं, घटे किञ्चन उत्पन्नं, किम् उत्पन्नं, ज्ञातता उत्पन्न इति तेषां मतम्। येन घट एव तस्य ज्ञानस्य विषयः नान्यः इति, ज्ञातता इति कारणादेव घटस्य नाम ज्ञानस्य घट एव विषयः न अन्यः इति विषयत्व अन्यथा अनुपपत्त्या। घटः इति ज्ञानं जातं घटज्ञाने घटः विषयः
इति विषयत्वं यत् स्वीकृतं विषयत्व अन्यथा अनुपपत्य अर्थापत्या एव ज्ञातता सिद्धिः न तु प्रत्यक्ष मात्रेण प्रत्यक्षेण एव इति न ज्ञातता द्वारा तत्र घटः विषयः अस्ति इति अस्माभिः ज्ञातम् इति मीमांसकः तत्र स्वमतम् उपस्थापयति तत्र नैयायिकः वदति मैवम् इति नैयायिकस्य अत्र सिद्धान्तः अस्ति मैवम् इति मैवम् स्वभावादेव विषयविषयितोपपत्तेः स्वभावादेव विषयविषयितोपपत्तेः आदौ पंक्तिं पठामि अर्थज्ञानयोः एतादृश एव स्वाभाविको विशेषः येन अनयोः विषयविषयीभावः इतरथा अतीत अनागतयोः विषयत्वं न स्यात् ज्ञानेन तत्र ज्ञातता जनन असंभवात् असति धर्मिणि धर्मजनन अयोगात् किञ्च ज्ञाततायाः अपि स्वज्ञान विषयत्वात् तत्रापि ज्ञातता अन्तरप्रसङ्गः तथा च अनवस्था अथ ज्ञाततान्तरम् अन्तरेणापि स्वभावादेव विषयत्वं ज्ञाततायाः एवं चेत् तर्हि घटादावपि किं ज्ञाततया इति अस्तु वा ज्ञातता तथापि तन्मात्रेण ज्ञानं गम्यते ज्ञातताविशेषेण प्रमाणज्ञान अभ्यभिचारेण ज्ञानप्रामाण्यमिति कुत एव ज्ञानग्राहकग्राह्यता प्रामाण्यस्य अथ केनचित् ज्ञातताविशेषेण प्रमाणज्ञान अभ्यभिचारेण ज्ञानप्रामाण्ये सह एव गृह्येते एवं चेत् अप्रामाण्येऽपि शक्यमिदं वक्तुं केनचित् ज्ञातताविशेषेण अप्रामाणज्ञान अभ्यभिचारेण ज्ञानप्रामाण्ये सहैव गृह्येते इति अप्रामाण्यमपि स्वत एव गृह्यता अथ एवम् अप्रामाण्यं परतः तर्हि प्रामाण्यमपि परत एव गृह्यता ज्ञानग्राहकात् अन्यतः इत्यर्थः इति नैयायिकस्य मतम् इति अग्रिमभागः अपि एतस्य अस्ति तदुक्त्वा सः विषयम् उपसंहरति ज्ञानं हि मानसप्रत्यक्षेणैव गृह्यते प्रामाण्यं पुनरनुमानेन तथा हि जलज्ञानानन्तरं जलार्थिनः प्रवृत्तिः द्वेधा फलवती अफला च इति तत्र या फलवती प्रवृत्तिः सा समर्था तया तज्ज्ञानस्य याथार्थ्यलक्षणं प्रामाण्यम् अनुमीयते प्रयोगश्च विवादाध्यासितं जलज्ञानं प्रमाणं समर्थप्रवृत्तिजनकत्वात् यन्न प्रमाणं तन्न समर्था प्रवृत्ति तन्न समर्थां प्रवृत्तिं जनयति यथा प्रमाणाभासः इति केवलव्यतिरेकी अत्र च फलवत्प्रवृत्तिजनकं यद् जलज्ञानं तत्पक्षः तस्य प्रामाण्यं साध्यम् यथार्थत्वम् इत्यर्थः न तु प्रमाकरणत्वम् स्मृत्यां व्यभिचारापत्तेः हेतुस्तु समर्थप्रवृत्तिजनकत्वम् फलवत्प्रवृत्तिजनकत्वमिति यावत् अनेन च केवलव्यतिरेक्यनुमानेन अभ्यासदशापन्नस्य ज्ञानस्य प्रामाण्ये अवबोधिते तद्दृष्टान्तेन जलप्रवृत्तेः पूर्वमपि तज्जातीयत्वेन लिङ्गेन अन्वयव्यतिरेकि अनुमानेन अन्यस्य ज्ञानस्य अनभ्यासदशापन्नस्य प्रामाण्यम् अनुमीयते तस्मात् परत एव प्रामाण्यम् न ज्ञानग्राहकेणैव गृह्यते इति चत्वार्येव प्रमाणानि युक्तिलेशोक्तिपूर्वकम् केशवो बालबोधाय यथाशास्त्रम् अवर्णयत् इति प्रमाणपदार्थः समाप्तः इति अत्र प्रमाणम् इति विषयम् उपसंहरति केशवमिश्रः ग्रन्थकारः तदनन्तरं प्रमेयः इति विषयं सः स्वीकरोति आदौ प्रमाणप्रमेय इति षोडशपदार्थाः निरूपयितुम् आरब्धाः एतावता सः प्रमाणम् इति विषयं निरूपितवान् अग्रे प्रमेयम् इति विषयं निरूपयिष्यति मैवम् इति अत्र नैयायिकस्य सिद्धान्तः अस्ति मैवम् स्वभावादेव
विषय विषयितोपपत्ते तत्र नैयायिकाः इदानीं कथयन्ति मैव एवम् अङ्गीकर्तुं न शक्यते श्रुतः प्रमाणम् इति भवतां मतं यदस्ति तदङ्गीकर्तुं न शक्यते स्वभाव किमर्थं न शक्यते स्वभावादेव विषय विषयितोपपत्तेः स्वभावेणैव विषयः विषयी अथवा विषय विषयिता विषयितायाः उपपत्तेः ज्ञानं जायते अर्थज्ञानयोः तादृश एव स्वाभाविकः विशेषः येन अनयोः विषयविषयीभावः अत्र मीमांसकाः यदुक्तवन्तः आसन् ज्ञानमन्यत् विषयः अन्यः तयोः तादात्म्यं नास्ति इति तत्र नैयायिकाः आक्षेपं प्रकटयन्ति भवन्तः न सम्यक् न अवगतवन्तः अर्थज्ञानयोः तादृश एव स्वाभाविकः विशेषः अर्थः अस्ति ज्ञानमस्ति तयोः स्वाभाविकः एव अयं विशेषः अस्ति सः विशेषः अस्ति इत्यतः एव तयोः विषयविषयीभावः अवगम्यते सः स्वाभाविकः एव स्वभावादेव तत्र स्वभावादिति अस्ति स्वभावादिति भवितव्यम् स्वभावादेव विषयविषयितोपपत्तेः तेषां स्वभावः एव खलु परस्परं लोकेऽपि भवन्तः द्रष्टुं शक्नुवन्ति विषयः कश्चन अस्ति ज्ञानं किञ्चन ज्ञानं जायते अयं घटः इति अयं घटः इत्यत्र घटः विषयः अस्ति अयं घटः इत्याकारकं ज्ञानमस्ति एतयोः द्वयोः विषयविषयिणोः स्वभावेनैव विषयविषयभावः अस्ति खलु स्वेषां स्वभावः अर्थज्ञानयोः तत्र कोऽपि किमपि अतिरिक्तम् इति स्वीकरणीयं नास्ति तादात्म्यमेव तत्र येन अनयोः विषयविषयभावः अयं स्वभावः एव इतरता अत्र नैयायिकाः वदन्ति एवं नाङ्गीक्रियते चेत् अतीत अनागतयोः विषयत्वं न स्यात् भवन्तः किं वदन्ति इदानीं ज्ञानमन्यत् तद्गतः विषयः अन्यः इति भवतां मीमांसकानां मतम् तर्हि अतीत अनागतविषये इदानीं किमपि ज्ञानं जातं यः कदाचित् किमपि ज्ञानं गृहीतम् इदानीं तस्य ज्ञानस्य विषयः इति वयं स्वीकुर्मः ह्यः मया घटः दृष्टः अयं घटः इति ज्ञानम् इदानीमहं तद् अयं घटः इति मम ज्ञानमस्ति अतीतं तत् पूर्वतनं यदि भवन्तः तद् भिन्नम् इति तथा वदन्ति इदानीं मया मम तत्र विषय ज्ञानस्य विषयत्वमेव न स्यात् अतीतमस्ति तद् अथवा अनागतं श्वः किमपि ज्ञानं मम जायते तस्य ज्ञानस्य एतादृश अतीत अनागतविषयस्य अतीत अनागतज्ञानस्य विषयत्वमेव न स्यात् ज्ञानेन तत्र ज्ञातता न सम्भवति खलु भवतां मते ज्ञानेन ज्ञातता इति अस्तु भवतां मते तथा अस्ति ज्ञानम् उत्पन्नं तेन ज्ञातता इति उत्पन्ना इति भवन्तः स्वीकुर्वन्ति किन्तु भवतां मते ज्ञातता इति उत्पन्नं कदा उत्पन्नं ज्ञानानन्तरम् उत्पन्नं किन्तु अतीत अनागतज्ञानविषये तथा वक्तुं न शक्यते खलु अतीतं ज्ञानमस्ति अतीतं ज्ञानं चेत् तत्र ज्ञातता उत्पन्ना इति कथं भवन्तः वदन्ति अस्तु अनागतं ज्ञानं चेत् ज्ञानमेव इतोपि नोत्पन्नं तर्हि तत्र ज्ञातता अस्ति इति भवन्तः कथं स्वीकुर्वन्ति असति धर्मिणि धर्मजनन अयोग धर्म एव नास्ति चेत् धर्म तस्मात् धर्मात् ज्ञातता इति धर्मः उत्पन्नः नाम धर्मी एव नास्ति चेत् तस्मात् ज्ञाततारूपधर्मः जातः इति कथं भवन्तः स्वीकर्तुं शक्नुवन्ति एतावदेव न इतोपि कश्चन दोषः अस्ति ज्ञाततायाः अपि स्वज्ञानविषयत्वात् तत्रापि ज्ञानान्तरप्रसङ्गः ज्ञाततायामपि तज्ज्ञानं किञ्चन अस्ति एव खलु तस्य ज्ञानं तत्र विषयः अस्ति घटमहं जानामि इति ज्ञातता तैः स्वीक्रियते तत्रापि किञ्चन ज्ञानमस्ति खलु घटमहं जानामि इति ज्ञानमस्ति तत्रापि तज्ज्ञानं विषयः इत्येवम् अनवस्था अपि अस्ति अत्र अनवस्था इति विषये अस्माभिः पूर्वं न पठितमस्ति अनवस्था नाम नैयायिकानां मते अप्रामाणिक अनन्तपदार्थज्ञान
धारा विश्रांत्यभावः अनवस्था इति। अप्रामाणिक अनंत पदार्थ कल्पना धारा विश्रांत्यभावः इति अनवस्थायाः लक्षणम्। अनवस्था इति कश्चन दोषः नैयायिकानां मते। अप्रामाणिक अनंत पदार्थ कल्पना धारा विश्रांत्यभावः एतदेव अनवस्थायाः लक्षणम्। अनंत कल्पना करणीया भवति इति अनवस्था दोषस्य एतद् लक्षणम्। इदानीं भवतां किमस्ति, घटमहं जानामि इति ज्ञातता इति भवद्भिः स्वीक्रियते। तस्यां ज्ञाततायामपि स्वज्ञानविषयत्वात् तत्रापि तज्ज्ञानं विषयः, तत्रापि ज्ञाततान्तरं, तत्र पुनः एका ज्ञातता, तत्र पुनः एका ज्ञातता इति अनंत कल्पना करणीया भवति। तथा अनंत कल्पना क्रियते चेत् नैयायम् अत्र शास्त्रेषु उच्यते अनवस्था इति दोषः, अनवस्था दोषः भवति, अतः तादृशी कल्पना न करणीया। अतः नैयायिकः वदति ज्ञाततां अन्तरेणापि, ज्ञाततां विनापि स्वभावादेव विषयत्वम् अस्ति ज्ञाततायाः, नाम विषयत्वं स्वभावादेव अस्ति, अतः ज्ञातता इति पृथक् किमर्थं स्वीकरणीयं, तद् नावश्यकम्। एवं चेत् तर्हि घटादावपि, घटेऽपि एवमेव भवति, अतः ज्ञातता इति किं ज्ञाततया, ज्ञातता इति पृथक् किमर्थं स्वीकरणीयम्? अस्तु वा ज्ञातता, अस्तु तुष्यतु दुर्जनन्यायेन ज्ञाततां स्वीकुर्मः, तथापि तन्मात्रेण ज्ञानं गम्यते। ज्ञातता विशेषेण प्रमाणज्ञान व्यभिचारेण ज्ञान प्रामाण्यमपि कुत एव ज्ञानग्राहक ग्राह्यता प्रामाण्यस्य? अस्तु भवतां मतमेव स्वीकुर्मः, ज्ञातता अस्ति इत्येव स्वीकुर्मः, किन्तु तेनैव ज्ञानं जायते, पुनः तत् प्रमाणम् इति पुनः अतिरिक्तं किम्? ज्ञातता विशेषेण, ज्ञातता विशेषः इति अस्ति, तेन प्रमाणज्ञान व्यभिचारेण प्रमाणज्ञानं प्रामाण्यं जायते, तेन ज्ञान प्रामाण्यं जायते इति कुत एव ज्ञान ग्राहक ग्राह्यता प्रामाण्यस्य? ज्ञाततया प्रामाण्यं स्वीकुर्मः, पुनः तद् अतिरिक्तं ज्ञान ग्राहक प्रामाण्यम् इति किमर्थम् अधिकं स्वीकरणीयम्? अथ केनचित् ज्ञातता विशेषेण प्रमाणज्ञान अव्यभिचारेण ज्ञान प्रामाण्ये सहैव गृह्येते। अस्तु ज्ञातता विशेषः अस्ति, ज्ञातता विशेषेण किं जायते, किं जायते? प्रमाणज्ञानं जायते अव्यभिचारेण, तत्र व्यभिचारः नास्ति, नाम ज्ञातता विशेषेणैव प्रमाणज्ञानं जायते इत्यस्ति। ज्ञान प्रामाण्ये सः एव गृह्येते, ज्ञानमपि गृह्यते तद्गत प्रामाण्यमपि सहैव गृह्येते, एतद्वयमपि मिलित्वा एव ज्ञायते। एवं चेत् अप्रामाण्येऽपि शक्यमिदं वक्तुम्, अप्रामाण्यज्ञानेऽपि एतद् वक्तुं शक्यते, ज्ञातता विशेषेण प्रमाणज्ञान अव्यभिचारेण ज्ञान अप्रामाण्ये सः एव गृह्येते, ज्ञानमपि गृह्यते अप्रामाण्यमपि गृह्यते मिलित्वा एव भवतां मतानुसारमिति। अप्रामाण्यमपि स्वतैव गृह्यतां, तर्हि भवतां मते अप्रामाण्यमपि स्वयमेव गृहीतव्यं भवति, भवतां मते तु किमस्ति? भवतां मते अप्रमाणभूतं ज्ञानमेव नास्ति, अत्र वयम् आक्षेपं कुर्मः। भवताम् इति एवं मतमस्ति ज्ञाततया तद्गतं प्रामाण्यमपि गृह्यते इति, तर्हि अप्रामाण्यज्ञानमपि तेनैव हेतुना, तेनैव न्यायेन भवतां यः तर्कः अस्ति तेनैव ज्ञानं तद्गतम् अप्रामाण्यं च मिलित्वा एव गृह्यते स्वत एव, स्वतः प्रमाणमेव भवतां मते। अथ एवम् अप्रामाण्यं परतः इति यदि भवन्तः वदन्ति, तथा नास्ति, अस्माकं मते केवलं प्रमात्मकमेव ज्ञानं, तत्र अप्रामाण्यम् अस्माभिः न गृह्यते, तर्हि अप्रामाण्यं परतः इति यदि भवन्तः वदन्ति, तर्हि प्रामाण्यमपि परतः एव स्वीकुर्वन्तु, ज्ञानग्राहकात् अन्यदस्ति तेनैव परतः प्रमाणं गृह्यते इति तथा स्वीकुर्वन्तु। अस्माकं मतम् अस्ति खलु, अस्माकं मतं किं परतः प्रमाणम् इति? अस्माकं मतं ज्ञानगतं प्रामाण्यं स्वयं गृह्यते इति न वदामः, परतः प्रमाणं। भवतां मते तदि अप्रामाण्यं परतः इति भवन्तः यदि पक्षं परिवर्तयितुमिच्छन्ति, तर्हि प्रमाणमपि परतः एव स्वीकुर्वन्तु भवन्तः, प्रामाण्यमपि परतः एव गृह्यतां,
ज्ञानग्राहकादन्यद् इति नैयायिकः आक्षेपं करोति। इतोपि नैयायिकस्य आक्षेपः अस्ति, समयाभावात् अत्र उपसंहरामः। उक्तेषु विषयेषु केऽपि प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति, अन्यथा कक्ष्याम् उपसंहरामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। सर्वेभ्यः धन्यवादः, शुभदिनम्।